हौ टु क्रियेट् ए सुपर् लैब्ररियन् इति स्पोकन् ट्युटोरियल् अनुशिक्षणे भवद्भ्यः स्वागतम्। अस्मिन् अनुशिक्षणे वयम् पेट्रोन् केटगरी योजयितुम्, पेट्रोन् क्रियेट् कर्तुम्, सुपर् लैब्ररियन् क्रियेट् कर्तुम् तथा एकम् निर्दिष्टम् माड्यूल् कृते स्टाफ् कृते आक्सेस् दातुम् ज्ञास्यामः। एतत् अनुशिक्षणम् रेकार्ड् कर्तुम् अहम् उबण्टु लिनक्स् ओएस् 16.04 तथा कोहा आवृत्तेः 16.05 उपयोगं करोमि। एतत् अनुशिक्षणम् अनुसर्तुं भवन्तः लैब्ररी सैन्स् जानीयुः। एतस्य अनुशिक्षणस्य अभ्यासार्थं कोहा इत्येतत् भवतां सिस्टम् मध्ये इन्स्टाल् करणीयम्, तथा कोहा मध्ये भवद्भिः एड्मिन् आक्सेस् प्राप्तम् अपि स्यात्। अधिकविवरणार्थं कृपया एतस्याः पर्चन्याः कोहा स्पोकन् ट्युटोरियल् सरणिं पश्यन्तु। पेट्रोन् केटगरी इत्येतत् कथं योजनीयम् इति ज्ञानपुरस्सरं वयम् आरभामहे। भवतां डेटाबेस् एड्मिनिस्ट्रेटर् यूसर्नेम् तथा पास्वर्ड् उपयुज्य कोहा मध्ये लागिन् कुर्वन्तु। कोहा एड्मिनिस्ट्रेशन् उपरि क्लिक् कुर्वन्तु। पेट्रोन्स् एण्ड् सर्क्युलेशन् अधः पेट्रोन् केटगरीस् उपरि क्लिक् कुर्वन्तु। पेट्रोन् केटगरीस् इत्येतत् नूतनं पुटम् उद्घाटितं भवति। न्यू केटगरी उपरि क्लिक् कुर्वन्तु। न्यू केटगरी इत्येकं नूतनं पुटम् उद्घाटितं भवति। कतिपयविवरणानि पूरयितुम् एतत् अस्मान् सूचयति। पूर्वमेव उक्तरीत्या रक्तवर्णेन चिह्नितानि फील्ड्स् सर्वाणि अनिवार्याणि इति अवधारयन्तु। अहम् अत्र कतिपयविवरणानि पूरितवान् अस्मि, कृपया एवमेव कुर्वन्तु। केटगरी टैप् निमित्तं ड्राप्डौन् लिस्ट्तः स्टाफ् चिन्वन्तु। ब्रांचेस् लिमिटेशन् निमित्तं आल् ब्रांचेस् चिन्वन्तु। तदनन्तरं पुटस्य अधः वर्तमानं सेव् उपरि क्लिक् कुर्वन्तु। अस्माभिः टङ्कितं केटगरी नाम पेट्रन् केटगरीस् पुटस्य उपरि दृश्यते। अत्र तत् लैब्ररी स्टाफ् इति उच्यते। एकेन साकं किञ्चन पेट्रन् केटगरी विरचितं वर्तते। अनन्तरं पेट्रोन् इत्येतं कथं संयोजनीयम् इति पठिष्यामः। उपरितन वामकोणे होम् उपरि क्लिक् कुर्वन्तु। क्रियेट् ए पेट्रोन् इति अस्माकं कृते सूच्यमानम् एकं डैलाग् बाक्स् सहितं कोहा होम् पुटम् उद्घाटितं भविष्यति। पेट्रोन् क्रियेट् करणम् अनिवार्यम् एव, नो चेत् डेटाबेस् एड्मिनिस्ट्रेटर् इति यदा भवति तदा कोहा इत्यस्य केचन भागाः कार्यं न कुर्वन्ति। डैलाग् बाक्स् मध्ये यथा सूचितं तथा क्रियेट् पेट्रोन् उपरि क्लिक् कुर्वन्तु। पर्यायरूपेण कोहा होम् पेज् मध्ये भवन्तः पेट्रोन्स् उपरि क्लिक् कुर्वन्तु। अहं क्रियेट् पेट्रोन् उपरि क्लिक् करोमि। किञ्चन नूतनं पुटम् उद्घाटितं भवति। न्यू पेट्रोन् इति ट्याब् उपरि क्लिक् कुर्वन्तु। ड्राप्डौन्तः अहं लैब्ररी स्टाफ् चिनोमि। एकं नूतनं पुटम् एड् पेट्रोन् लैब्ररी स्टाफ् उद्घाटितं भवति। अधुना विविधानां विभागानाम् अधः आवश्यकानि विवरणानि पूरयन्तु। पेट्रोन् ऐडेण्टिटि, मेन् एड्रेस्, कान्टेक्ट् इत्यादयः। अत्र प्रदर्शितरीत्या अहं कांश्चन विवरणानि पूरितवान्। अत्र कृतायाम् आवल्यां कस्यचित् फील्ड् कृते भवतां समीपे विवरणं नास्ति चेत् तदानीं तद् रिक्तम् एव भवतु। वीडियो स्थगयित्वा तथा सर्वाणि विवरणानि पूरयन्तु, पश्चात् वीडियो पुनः आरभन्ताम्। लैब्ररी मेनेज्मेण्ट् विभागस्य अधः कार्ड् नम्बर् इति फील्ड् समीकुरुत। अवगच्छतु, सङ्ख्या एकं कोहातः स्वयमेव रचितं वर्तते। अतः भवतां कोहा इण्टर्फेस् मध्ये भवन्तः अन्यां सङ्ख्यां पश्यन्ति। पश्चात् लैब्ररी अस्ति। ड्राप्डौन्तः अहं स्पोकन् ट्युटोरियल् लैब्ररी चिनोमि। स्मरन्तु, स्पोकन् ट्युटोरियल् लैब्ररी अस्यां सरण्याम् आदौ रचितम् आसीत्। भवद्भिः अन्यं नाम दत्तं चेत् अत्र तन्नाम चिन्वन्तु। केटगरी निमित्तं ड्राप्डौन्तः अहं लैब्ररी स्टाफ् इति चिनोमि। अपेक् स्टाफ् लागिन् विभागस्य अधः यूसर्नेम् तथा पास्वर्ड् यच्छन्तु। प्रत्येकेन नूतनेन उपयोक्तृणा नूतनं यूसर्नेम् तथा पास्वर्ड् क्रियेट् कर्तव्यम्। अहं यूसर्नेम् इत्येतत् बेल्ला इति, पास्वर्ड् इत्येतं लैब्ररी इति ददामि।
कन्फर्म् पास्वर्ड् फील्ड् मध्ये पुनः एतत् पास्वर्ड् यच्छन्तु। एतत् यूसर्नेम् तथा पास्वर्ड् स्मरणे स्थापयन्तु। स्टाफ् कृते रैट्स् पर्मिशन् दातुम् अनन्तरम् एतत् उपयुज्यते। सर्वेषां विवरणानां पूरणानन्तरं पुटस्य उपरितनकोणं गत्वा तथा सेव् उपरि क्लिक् कुर्वन्तु। पेट्रोन् नाम तथा कार्ड् नम्बर् सह किञ्चन नूतनं पुटम् उद्घाटितं भवति। अस्मिन् सन्दर्भे आदौ उक्तरीत्या पुटस्य कार्ड् नम्बर् 1 सह पेट्रोन् इत्येतत् मिस् बेल्ला टोनि इति वर्तते। विभागान् एडिट् कर्तुं तत्तद्विभागानाम् अधः विद्यमानं एडिट् ट्याब् उपरि क्लिक् कुर्वन्तु। अधुना वयं पेट्रोन्स् निमित्तं पर्मिशन्स् कथं दातव्यम् इति पठामः। तस्मिन्नेव पुटे मोर् इति ट्याब् अभिज्ञाय तथा सेट् पर्मिशन्स् उपरि क्लिक् कुर्वन्तु। सेट् पर्मिशन्स् फार् बेल्ला टोनि इति शीर्षकयुक्तं किञ्चन नूतनं पुटम् उद्घाटितं भवति। सुपर् लैब्ररियन् एक्सेस् टु आल् लैब्ररियन् फङ्क्षन्स् कृते चेक् बाक्स् क्लिक् कुर्वन्तु। पश्चात् पेज् अधः विद्यमानं सेव् उपरि क्लिक् कुर्वन्तु। इदानीं सर्व लैब्ररी फङ्क्षन्स् निमित्तं एक्सेस् युतं सुपर् लैब्ररियन् मिस् बेल्ला टोनि इत्येतत् क्रियेट् कृतं वर्तते। एतत् सुपर् लैब्ररियन् अकौण्ट् द्वारा वयम् एकस्मै स्टाफ् कृते रैट्स् अथवा पर्मिशन्स् दातुं शक्नुमः। अतः कोहा लैब्ररी मेनेज्मेण्ट् सिस्टम् मध्ये एतत् मुख्यं पात्रं वहति। एकं निर्दिष्ट माड्यूल् निमित्तं स्टाफ् निमित्तं एक्सेस् इत्येतत् कथं दातव्यम् इति अधुना वयं पठामः। भवताम् इदानीन्तन डेटाबेस् एड्मिनिस्ट्रेटिव् यूसर् इति सेशन्तः लागौट् कुर्वन्तु। एतत् कर्तुम् उपरितन दक्षिणकोणं गत्वा तथा नो लैब्ररी सेट् उपरि क्लिक् कुर्वन्तु। ड्राप्डौन्तः लागौट् उपरि क्लिक् कुर्वन्तु। इदानीं सुपर् अकौण्ट् तः लागिन् कुर्वन्तु। सुपर् लैब्ररियन् द्वारा अन्यत् किञ्चन माड्यूल् एक्सेस् कर्तुम् अन्यस्य स्टाफ् कृते रैट्स् अथवा पर्मिशन् दातुं शक्यते। उदाहरणार्थं केटलागिङ्ग् माड्यूल्, सर्क्युलेशन् माड्यूल्, सीरियल् कण्ट्रोल्, एक्विजिशन् इत्यादयः। आदौ विवृतरीत्या इव एकं पेट्रोन् क्रियेट् कुर्वन्तु। न्यू पेट्रोन् इति ट्याब् उपरि क्लिक् कुर्वन्तु। ड्राप्डौन्तः लैब्ररी स्टाफ् चिन्वन्तु। सेल्युटेशन् इत्येतत् मिस् इति चिन्वन्तु। सर्नेम् इत्येतत् समृद्धि इति लिखन्तु। केटगरी निमित्तं ड्राप्डौन्तः लैब्ररी स्टाफ् चिन्वन्तु। अन्यत् किमपि आप्शन् न चिन्वन्तु। अपेक् स्टाफ् लागिन् विभागस्य अधः यूसर्नेम् इत्येतत् समृद्धि तथा पास्वर्ड् इत्येतं पेट्रोन् इति यच्छन्तु। कन्फर्म् पास्वर्ड् फील्ड् मध्ये पुनः एतदेव पास्वर्ड् यच्छन्तु। एतत् यूसर्नेम् तथा पास्वर्ड् स्मरन्तु। किमर्थम् इति चेत् अग्रे स्टाफ् इति लागिन् कर्तुम् एतानि उपयुज्यन्ते। सर्वेषां विवरणानां पूरणानन्तरं पेज् इत्यस्य उपरितनकोणे विद्यमानं सेव् उपरि क्लिक् कुर्वन्तु। इदानीम् एतत् पेट्रन् कृते पर्मिशन्स् प्रयच्छन्तु। मोर् इति ट्याब् प्रति गत्वा तथा सेट् पर्मिशन्स् उपरि क्लिक् कुर्वन्तु। सेट् पर्मिशन्स् फार् समृद्धि इति शीर्षकयुक्तम् एकं नूतनं पुटम् उद्घाट्यते। एतत् अस्माभिः क्रियेट् कृत पेट्रोन् नाम युक्तमस्ति। सर्क्युलेट् चेक्औट् एण्ड् चेक् इन् ऐटम्स् निमित्तं चेक्बाक्स् उपरि क्लिक् कुर्वन्तु। अनन्तरं केटलाग् रिक्वैर्ड् फार् स्टाफ् लागिन् निमित्तं चेक्बाक्स् उपरि क्लिक् कुर्वन्तु। तथैव बरोवर्स् एड् मोडिफै एण्ड् व्यू पेट्रोन् इन्फार्मेशन् उपरि क्लिक् कुर्वन्तु। अनन्तरं योजनचिह्नस्य उपरि क्लिक् कुर्वन्तु। रिसर्व् फार् अदर्स् प्लेस् एण्ड् मोडिफै होल्ड्स् फार् पेट्रोन्स् उपरि क्लिक् कुर्वन्तु। अनन्तरं एडिट् केटलाग् इति ट्याब् प्रति आगच्छन्तु। योजनचिह्नस्य उपरि क्लिक् कुर्वन्तु तथा एडिट् केटलाग् मोडिफै बिब्लियोग्राफिक् होल्डिङ्ग्स् डेटा उपरि क्लिक् कुर्वन्तु। तदनन्तरं एक्विजिशन् इति ट्याब् प्रति गच्छन्तु। योजनचिह्नस्य उपरि क्लिक् कुर्वन्तु तथा एक्विजिशन्, एक्विजिशन् एण्ड् आर् सजेशन् मेनेज्मेण्ट् उपरि क्लिक् कुर्वन्तु।
पश्चात् टूल्स् ट्याब् निमित्तम् अत्र विद्यमानयोजनचिह्नस्य उपरि क्लिक् कुर्वन्तु तथा बैच अपलोड पेट्रोन इमेजेस अपलोड पेट्रोन इमेजेस इन ए बैच और वन एट ए टाइम उपरि क्लिक् कुर्वन्तु अनन्तरं एडिट पेट्रोन्स परफॉर्म बैच मॉडिफिकेशन ऑफ पेट्रोन्स उपरि क्लिक् कुर्वन्तु अपि च इम्पोर्ट पेट्रोन्स इम्पोर्ट पेट्रोन डेटा चिन्वन्तु पश्चात् एडिट अथॉरिटीज उपरि क्लिक् कुर्वन्तु तदनन्तरं रिपोर्ट्स एलो एक्सेस टू द रिपोर्ट्स मॉड्यूल टैब प्रति आगच्छन्तु योजनाचिह्नस्य उपरि क्लिक् कुर्वन्तु तथा एक्सिक्यूट रिपोर्ट्स एक्सिक्यूट एसक्यूएल रिपोर्ट्स इत्येतत् चिन्वन्तु अनन्तरं पुटस्य अधः विद्यमानं सेव् उपरि क्लिक् कुर्वन्तु एतेन वयं मिस् समृद्धि इति नामकं लैब्ररी स्टाफ् कृते आवश्यकानि सर्वाणि रैट्स् दत्तवन्तः इदानीं सुपर लैब्ररियन् अकौण्ट् तः लागौट् कुर्वन्तु एवं कर्तुम् उपरितनदक्षिणकोणं गच्छन्तु स्पोकन् ट्युटोरियल् लैब्ररी उपरि क्लिक् कुर्वन्तु ड्राप्डौन् तः लागौट् उपरि क्लिक् कुर्वन्तु एतेन सह वयम् अस्य अनुशिक्षणस्य अन्ते आगतवन्तः संक्षेपेण अस्मिन् अनुशिक्षणे वयम् पेट्रोन् केटगरी योजयितुं पेट्रोन् क्रियेट् कर्तुं सुपर् लैब्ररियन् क्रियेट् कर्तुं तथा किञ्चन निर्दिष्ट माड्यूल् निमित्तं स्टाफ् कृते एक्सेस् दातुं ज्ञातवन्तः गृहकार्यनिमित्तं किञ्चन नूतनं पेट्रोन् केटगरी रीसर्च् स्कालर् इत्याख्यं योजयन्तु सुपर् लैब्ररियन् निमित्तं गृहकार्यम् अधः विद्यमानं रोल् निमित्तं किञ्चन नूतनं स्टाफ् योजयन्तु सर्वाणि केटलागिङ्ग् रैट्स् यच्छन्तु तथा सर्वाणि एक्विजिशन् रैट्स् योजयन्तु अस्यां पर्जन्यां विद्यमानं वीडियो स्पोकन् ट्युटोरियल् योजनायाः सारः वर्तते कृपया डौन्लोड् कृत्वा पश्यन्तु स्पोकन् ट्युटोरियल् परियोजनासमूहः कार्यशालाः चालयति तथा प्रमाणपत्राणि अपि प्रयच्छति अधिकविवरणार्थं कृपया अस्माकं कृते लिखन्तु कृपया भवतां प्रश्नाः निमेषः तथा सेकेण्ड् संयोज्य अस्मिन् फोरम् मध्ये पोस्ट् कुर्वन्तु स्पोकन् ट्युटोरियल् परियोजना NMEICT MHRD भारतसर्वकारतः धनसाहाय्यं प्राप्तवती अस्ति अस्याः संस्थायाः विषये अधिकं विवरणम् अस्यां पर्जन्यां लभ्यते अस्य अनुशिक्षणस्य अनुवादकः डाक्टर् उदयन हेगडे तथा ध्वनिः श्रीनवीनभट्टः उप्पिनपट्टणम् धन्यवादाः